ശതശ്ലോകി രാമായണം शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शारदा शारदां भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिस्सन्निधिं क्रियात् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदम् दर्शितं येन तस्मै श्रीगुरवे नमः कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् अञ्जनानन्दनं वीरं जानकीशोकनाशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षाद् रामायणात्मना रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय পতনে <tay> নম <tay>, तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान्तः कस्समर्थस्चा कस्ये कप्रिय दर्शना हा आत्मवान कोजिता क्रोधो द्वितीमान को, को नसुई कहा कस्या विभ्यति देवास्चा जातरोषस्य संयुगे येतेदिच्छा म्याहम् श्रोतुं परम काउतु हलम्हीमे महर्षे त्वं समर्थोऽसि ज्ञातुमेवंविधं नरं श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकेर्नारदो वचः श्रूयतामिति चामन्त्र्या प्रहुष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव एत्वया कीर्तिता गुणाः मुने व्याम्य हम बुद्ध नरः इक्ष्वाकुवंश प्रभवो रामो नाम नियतात्मा महावीर्यो महवी धृतिमान वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः सो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुररिन्दमः आजानुबाहुस्सुशिराः सुललाटस्सु विक्रमः समसमभिवत्ताङ्गः स्निग्धवर्ण प्रतापवान पीन वक्षा विशालाक्षो लक्ष्मीवान शुभ लक्षण धर्म सत्य संध प्रजा चितेरथ यशस्वी ज्ञान संपन्न शुचिर्वश्य सधिमान प्रजापति सीमा रक्षिता जीवलोक धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः शास्त्रातत्व स्मृतिमा प्रतिभालोक प्रियसाधु आदीनात्मा विचक्षणिगत सद् सामद्र इव सिंधु आर्यसर्व सद प्रियर्शन सर्वगुणोपेत कौसल्यानंदवर्धन सम्र धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इव परः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमम् ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां <coughs> प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः सस्याभिषेकसंभारान् दृष्ट्वा भार्यार्थकैकयी पूर्वं दत्तवरा देवी वरमेन मया च विवासनञ्च रामस्य भरतस्याभिषेचनं ससत्यवचनाच्च धर्मपाशेन वासयामास सुतम् रामम् दशरथः प्रियम् स जगाम वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेयाः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रातरमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षण सम्पन्ना नारीणामुत्तमावधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च श्रृङ्गिमेरपुरे सूतं गङ्गाकुले व्यसर्जयत् गुहमासाद्य धर्मात्मा